कार्यक्रम के पुण्यार्जक हैं श्री राजेंद्र प्रसाद जी जैन, श्रीमती ममता जी जैन, श्री प्रशांत जी जैन, श्रीमती दिव्या जैन, पारस जैन, भरत जैन एवं समस्त परिवार मुंबई। निजडेरपि ताप्तं ज्ञात्वा पिबर्ति वसते परमादिदेवं त्वां सीयचलमश्रणोन्मतनाय देव। ॐ ह्रीं श्रीं क्लीं ऐं अरं वं वं हं हं सं सं तं तं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावे द्रावे नमोरते भगवते श्रीमते पवित्रेन्द्रं करोमि स्वाहा। ह्रीं नमो रंताणु नमो सिद्धाणु नमो आर्याणु नमो वज्रायाणु नमो लोहि सब साहुणु। ओम नमो रते भगवते प्रक्षिणासे दोषम दिव्य तेजोमूर्ते नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्ननाशनाय सर्वरोगा पृथ्वीनाशनाय सर्पक्षद्रुनाशनाय सर्वशामडानुविनाशनाय ओम राम ह्रीं रूम रोम रे ऐसी औसा नमः। सर्वे शांतिं तुष्टि पुष्टिं चे। ओम रूम छुम पट कीटिम कीटिम गाते गाते परविज्ञान स्फुटे स्फुटे सहस्रनाम छिन छिन परमंत्रान बिन बिन श्याम शव रूप सर्वे शांति। ओम ह्रीं श्रीं क्लीं नमः सियाउसा अनाथ विद्याय नमो रेंताणम रोम सर्वे शांति। ओम ऐराम श्रीं आरूम उरोम सारे जद्दा विनाशनाय ह्रीं श्री शांतिनाथाय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय असोत्तरु सत्प्रार्थियारि म्हणताय असोत्तरु सत्प्रार्थियार सोदाय नम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय सुरपुष्प सत्प्रार्थियार म्हणताय सुरपुष्प सत्प्रार्थ्याय सोमदाय बम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय दिव्यधनु सत्प्रार्थियार म्हणताय दिव्यधनु सत्प्रार्थियारे सोमन वरदाय बम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय चामृतोल सत्प्रार्थियार म्हणताय चामृतोल सत्प्रार्थ्या सोदाय रम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय सिंहासन सत्प्रार्थियार म्हणताय सिंहासन सत्प्रार्थियार सोदाय रम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय बामण सत्प्रार्थियार म्हणताय बामण सत्प्रार्थियार सोदाय जम लम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय दुंदुवी सत्प्रार्थियार म्हणताय दुंदुवी सत्प्रार्थियारे सोमदाय समलम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय छत्रत्र सत्प्रार्थियारे म्हणताय छत्रत्र सत्प्रार्थियारे सोमदाय कमलम ह्रीं बीजाय सर्वपद्र शांतिराय नमः सर्वे शांति। ओम ह्रीं श्री शांतिनाथाय प्रार्थना सहिताय बीजाष्टमण्ड म्हणताय सर्व शांतिराय नमः सर्वे शांति। ओम ह्रीं अरुण नमो जिनाणम ओम ह्रीं अरुण नमो ओहि जिनाणम ओम ह्रीं अरुण नमो परमहि जिनाणम ओम ह्रीं अरुण नमो सब्बहि जिनाणम ओम ह्रीं अरुण नमो अनंतहि जिनाणम ओम ह्रीं अरुण नमो कोट्टबुद्धिनम ओम ह्रीं अरुण नमो बीजबुद्धिनम ओम ह्रीं अरुण नमो पादानुसारिणम ओम ह्रीं अरुण नमो संभिन्न सुधारणम ओम ह्रीं अरुण नमो स्वयंबुधाणम ओम ह्रीं अरुण नमो पत्तयबुधाणम ओम ह्रीं अरुण नमो बोहिबुधाणम ओम ह्रीं अरुण नमो उजुमदीनम ओम ह्रीं अरुण नमो विउल्मदीनम ओम ह्रीं अरुण नमो दशपुवीर्णम ओम ह्रीं अरुण नमो चौदशपुवीर्णम ओम ह्रीं अरुण नमो अष्टमहानिमित्तकुशलाणम ओम ह्रीं अरुण नमो विउड्डिपताणम ओम ह्रीं अरुण नमो विजहाराणम ओम ह्रीं अरुण नमो चारणाणम ओम ह्रीं अरुण नमो पाणसमणाणम ओम ह्रीं अरुण नमो आकाशगामिनम ओम ह्रीं अरुण नमो आसीविषाणम। ॐ ह्रीं अरुणमुदिटिविषाणम्। ॐ ह्रीं अरुणम् उगत्तवाणम्। ॐ ह्रीं अरुणमुदितत्तवाणम्। ॐ ह्रीं अरुणमुतत्तवाणम्। ॐ ह्रीं अरुणमहातवाणम्। ॐ ह्रीं अरुणमघोरतवाणम्। ॐ ह्रीं अरुणमघोरगुणाणम्। ॐ ह्रीं अरुणमघोरप्रकमाणम्। ॐ ह्रीं अरुणमघोरुम्बारीर्णम्। ॐ ह्रीं अरुणम अमसिपतारणम्। ॐ ह्रीं अरुणमखिलसिपतारणम्। ॐ ह्रीं अरुणमजलसिपतारणम्। ॐ ह्रीं अरुणमविड्डसिपतारणम्। ॐ ह्रीं अरुणमसब्बसिपतारणम्। ॐ ह्रीं अरुणममणबलीर्णम्। ॐ ह्रीं अरुणमवचिबलीर्णम्। ॐ ह्रीं अरुणमकायबलीर्णम्। ॐ ह्रीं अरुणमखीरसवीर्णम्। ॐ ह्रीं अरुणमसपिशवीर्णम्। ॐ ह्रीं अरुणममहुसवीर्णम्। ॐ ह्रीं अरुणमअमीयसवीर्णम्। ॐ ह्रीं अरुणोखिमहाणसाणम्। ॐ ह्रीं अरुणमवड्डमाणाणम्। ॐ ह्रीं अरुणमलोयसवसिद्धायदनानम्। ॐ ह्रीं अरुणमो भयवदो महदी महावीर वड्डमान बुद्धिर्सिंचरी सर्वशान्तिर्भवतु। ॐ नमो भगवतो वड्डमानस्य ऋषस्य जस्य चक्रं जलं तं गच्छै आयासं पायालं लोयाणं भूयाणं जुएवा विवादेवा रणान्यवा थमणेवा मोहणेवा सब जीव सताण अपराजितो भवतु मे रक्ष रक्ष। तव भक्ति प्रसादात लक्ष्मीपुर राज्य के पद भ्रष्टोदय दुर्सचक्र पर चक्र भौद्रव प्रचंड पवन जल पौद्रव साटनी डाटनी भूत पिशाचोपद्रव दुर्भिक्ष व्यापार नाशनं भवतु। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारुणमस्तु। सर्वेषां ओम ह्रीं श्री आचार्य विद्यासागर जी महाराज, ओम श्री मुनि श्री 108 दुर्लभ सागर जी महाराज, ओम ह्रीं श्री 108 संभव सागर जी संतान सागर जी महाराज स्वास्थ्य लाभ हेतु एवं इस माह के प्रायोजक प्रशांत दिव्या भरत पारस मुंबई निवासी स्थायी शांतराकर्ता दिनेश रेखा दिवेश दिशा गंगवाल मुंबई परिवार से आज के शांतिधारा करता चेतन कुमार अशोक कुमार पांडे कन्नड़ निवासी संजय कुमार जी नंदलाल जी सिटी कन्नड़ निवासी राजकुमार शांतिलाल चूड़ीवाल शांति कुमार चूड़ीवाल कन्नड़ निवासी जय कुमार वर्धमान ठुलिया कन्नड़ निवासी समाजस्य कन्नड़ समाजस्य तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुलरोत्तम सदा सन्तु, सधर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं रमणं संकल्याण मंडल मोक्ष पुरुषार्थस्य भवतु। संपूजिकानां प्रतिपालकानां यतीन्द्र तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ये करोतु शांतिं भगवान जी ने। इस कार्यक्रम के पुण्यार्जक थे श्री राजेंद्र प्रसाद जी जैन, श्रीमती ममता जी जैन, श्री प्रशांत जी जैन, श्रीमती दिव्या जैन, पारस जैन, भरत जैन एवं समस्त परिवार मुंबई।